ॐ शुक्लां वरधरं विष्णुं शिशुवर्णं चतुर्भुजं प्रसन्नवरं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरां तस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुःसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधरजे गोपवधूतीतिकूलचौराय तस्मै कृष्णाय नमः। संसारमहीर्वस्य बीजाय चूडामणीकृतविधिर्वलयीकृतवासुभिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। तत्र प्रत्यक्ष प्रमां प्रति इन्द्रियं करणम् इति एतावत्पर्यन्तम् आगतम्। इदानीं प्रसङ्गवशात् इन्द्रिय अर्थ संयोगवशादेव प्रत्यक्षं भवति, तर्हि तत्र तादृश सम्बन्धस्य इन्द्रियार्थसम्बन्धस्य सन्निकर्षः इति संज्ञा, तत् कतिविधः ततः कीदृशं प्रत्यक्षं भवितुमर्हति इत्यादिकम् इत उत्तरं विचार्यते। अन्यच्च किं किं प्रत्यक्षे सहकारिकारणं भवितुमर्हति इत्यपि अत्र इतः परं विचार्यते। षड्विधं सन्निकर्षम् उदाहरणद्वारा दर्शयति द्रव्यग्रह इति कथमस्ति। द्रव्यग्रहस्तु संयोगात् संयुक्तसमवायतः। द्रव्यग्रहः नाम द्रव्यप्रत्यक्षं, तु संयोगात् नाम इन्द्रियसंयोगजन्यम्। इन्द्रियसंयोगः द्रव्यप्रत्यक्षे कारणं, द्रव्यसमवेतप्रत्यक्षम् इन्द्रियसंयुक्तसमवायजन्यम् एवमग्रेपि। तर्हि अत्र बहु अधिकं किमपि वक्तव्यं नास्ति, पूर्वं बहुधा इदं विचारितमेव न्यायबोधिन्यादिषु दीपिकादिषु च दीपिकादिषु च। वस्तुतस्तु द्रव्यचाक्षुषं प्रति चक्षुःसंयोगः कारणं। अत्र वस्तुतस्तु इत्यनेन किमुच्यते इत्युक्तौ, प्रत्यक्षं प्रति इति इन्द्रियसंयोगः इति साधारणकार्यकारणभावः अत्र न अभिप्रेतः, अपि तु तत्तच्चाक्षुषं नाम तत्तत्प्रत्यक्षं प्रति। षड्विधं प्रत्यक्षं, षड्विधानि इन्द्रियाणि, तत्र तत्तदिन्द्रियाणां तत्तत् विषयैस्सह सम्बन्धेन तत्तत्प्रत्यक्षं जायते इति तत्र विशिष्यैव कार्यकारणभावः भवति, न तु साधारणतया तत्र कार्यकारणभावः सम्भवति इत्यभिप्रायः। अतः वस्तुतस्तु इत्यनेन उच्यते। वस्तुतस्तु द्रव्यचाक्षुषं प्रति, नाम इदानीं चाक्षुषमित्युक्तं प्रत्यक्षमिति नोक्तं, द्रव्यचाक्षुषं प्रति चक्षुःसंयोगः, द्रव्यस्पार्शनं प्रति त्वक्संयोगः इत्येवं रूपेण तत्र विशिष्यैव कार्यकारणभावः स्वीकर्तव्यः भवति, न तु द्रव्यप्रत्यक्षं प्रति इन्द्रियसंयोगः इति तत्र वस्तुगत्या अभिप्रेतम् इत्यभिप्रायः। अत्र द्रव्यचाक्षुषं प्रति चक्षुःसंयोगः कारणं, द्रव्यसमवेतचाक्षुषं प्रति चक्षुःसंयुक्तसमवायः कारणं, द्रव्यसमवेतसमवेतचाक्षुषं प्रति चक्षुःसंयुक्तसमवेतसमवायः एवमन्यत्रापि विशिष्यैव कार्यकारणभावः इदमत्र अभिप्रेतं। विशिष्यैव कार्यकारणभावः, तत्र साधारणतया कार्यकारणभावः इति वक्तुं नैव शक्यते इत्यभिप्रायः। परन्तु तर्हि इदानीम् इदं सर्वं तु स्पष्टम् एव यत् शब्दप्रत्यक्षं प्रति श्रोत्रसमवायः, शब्दत्वादिशप्रत्यक्षं प्रति श्रोत्रसमवेदसमवायः इत्येवं रूपेण तत्र तत्र कारणानि इति इदं सर्वं पूर्वत्र ग्रन्थेषु आगतमित्यतः अधिकमत्र नैव विव्रीयते। इदानीम् अत्र आशङ्का भवति, इदानीं पृथिवीत्वजातिं प्रति जातिप्रत्यक्षं, नाम इदानीं यथा घटे घटत्वमस्ति तथैव पृथिवीत्वमपि अस्ति, तर्हि पृथिवीत्वचाक्षुषे तत्र किं कारणम् इत्युक्तौ चक्षुःसंयुक्तसमवायः कारणं, चक्षुःसंयुक्तसमवायः कारणम् इत्येवं रूपेण अस्ति। तर्हि पृथिवीत्वम् इदं यदस्ति सा जातिः एका एव, तर्हि यत् पृथिवीत्वं घटे विद्यते तदेव पृथिवीत्वं परमाणुवपि विद्यते, तर्हि किन्तु घटमेव तत्र घटघटं पृथिवीत्वमेव प्रत्यक्षं भवति न तु परमाणुगतम् इति कथं वा उपपादयितुं शक्यते इति इत्यादिकम् अत्र भवति इदानीं। परन्तु पृथिवी परमाणु नीले नीलत्वं पृथिवीत्वं च चाक्षुषा कथं न गृह्यते। पृथिवी नाम पार्थिव परमाणुगत नीलरूपं प्रति नीलं अथवा पार्थिव परमाणुगत नीलरूपगत नीलत्वजातेः वा पार्थिव परमाणुगत पृथिवीत्वजातेर्वा स्तुतो वा चाक्षुष प्रत्यक्षं न भवति। तत् पृथिवीत्वं चक्षुषा कथं न गृह्यते, तद्गतं यन्नीलत्वं तद्वा कुतो न गृह्यते। किमर्थं त पूर्वम् उक्तं खलु उद्भूतरूपादिकम् अपेक्षते, तर्हि इत्युक्तौ उद्भूतरूपादिसम्बन्धस्तु परम्परया तत्रापि अस्ति। तत्र परम्परया उद्भूतसम्बन्धस्य महत्त्वसम्बन्धस्य च महत्त्वं षड्विधे हेतुः इत्युक्तं,
वक्तुं शक्यते यत् परमाणो महत्त्वं नास्ति इत्यतः इति चेत् तथा नास्ति, यद्यपि परमाणो महत्त्वं नास्ति तृणीके महत्त्वमस्ति, तर्हि तच्च महत्त्वं स्वसमवायि समवायित्वसम्बन्धेन परमाणुना सह अपि तत् सम्बद्धं भवति, तर्हि परम्परया तत्र महत्त्वसम्बन्धोऽप्यस्ति, उद्भूतरूपसम्बन्धोऽप्यस्ति इत्यतः कुतो वा पार्थिवपरमाणुगतनीलं वा नैव गृह्यते, अथवा तद्गत नीलत्वजातिर्वा पृथिवीत्वजातिर्वा कुतो वा न गृह्यते इति आशंका, तथा हि तदेव उपपाद्यते, तथा हि नीलत्वं जातिरेकैव, सा तु एका एव जातिः, तच्च नीलत्वं घटनीले नाम घटगते नीले नीलरूपे, परमाणुनीले परमाणुगतनीलरूपे च वर्तते, उभयत्रापि समानमेव, तथा च महत्त्वसम्बन्धः घटनीलमादाय वर्तते, महत्त्वसम्बन्धः नीलत्वजात्या, महत्त्वसम्बन्धस्तु घटान्तर्भावेन घटनीलमादाय, नाम घटे नीलत्वं विद्यते, पुनः क्षम्यतां, घटे महत्त्वमस्ति घटे नीलरूपमस्ति, तर्हि महत्त्वस्य सम्बन्धः कथमस्ति, स्वसमवायि समवेतत्वसम्बन्धेन महत्त्वसम्बन्धः नीलरूपे अस्ति, तत्र च नीलत्वमस्ति, तर्हि तत्र सम्बन्धो महत्त्वसम्बन्धोऽपि अस्ति, उद्भूतरूपसम्बन्धस्तु उभयमादाय एव वर्तते, उद्भूतरूपसम्बन्धस्तु घटमादाय घटगत नीलमादाय अथवा परमाणुः अपि उद्भूतरूपमस्ति, तर्हि कथञ्चित् वा तत्र उद्भूतरूपसम्बन्धोऽपि उपपादयितुं शक्यते, एवं पृथिवीत्वेऽपि घटमादाय नाम घटान्तर्भावेण महत्त्वसम्बन्धो अस्ति, महत्त्वसम्बन्धः अस्ति, तर्हि इति एकः प्रश्नः। एवमेव वायौ तदीयस्पर्शादौ च सत्तायाः चाक्षुषप्रत्यक्षं स्यात्, एवमेव कुतो वा नीलत्वस्य परमाणुनीलगतनीलत्वस्य परमाणुगतपृथिवीत्वस्य प्रत्यक्षं न भवति इति एकं। द्वितीयं वायौ एवं वायुगतस्पर्शे च सत्ता अस्ति, तर्हि तादृशसत्ताजातेश्च कुतो वा न इति यदि अङ्गीक्रियते परम्परया सम्बन्धेन महत्वादिसम्बन्धेन परम्परया यदि अङ्गीक्रियते किं प्रत्यक्षं परमाणुगतनीलत्वस्य, तर्हि किं भवति इत्युक्तौ वायौ या सत्ता विद्यते तस्याः अपि प्रत्यक्षं स्यात्, वायुस्पर्शे विद्यमानसत्तायाः अपि, यतः सत्ता तु एका एव जातिः, सा सत्ता जातिः पृथिवीव्यां विद्यते, तर्हि पृथिव्यां सत्ता जातिः प्रत्यक्षं भवति, सत्ता जातेः प्रत्यक्षं भवति चेत् तर्हि वायौ अपि तस्य प्रत्यक्षं स्यात् इत्यतः, इति एवं रूपेण तत्र यदि पृथक्तया पृथक् एव तेषां कारणत्वं यदि अङ्गीक्रियते तर्हि एतादृशदोषः स्यात् इत्यतः किमुच्यते, तस्मात् उद्भूतरूपावच्छिन्नमहत्त्वावच्छिन्नचक्षुःसंयुक्तसमवायस्य द्रव्यसमवेतचाक्षुषे कारणत्वं वक्तव्यं, नाम उद्भूतरूपावच्छिन्नः महत्त्वावच्छिन्नः यः चक्षुःसंयुक्तसमवायः तादृशः एव समवायः द्रव्यसमवेतचाक्षुषे प्रत्यक्ष कारणं भवति, तर्हि किं जातम् इदानीम् अत्र सहकारिकारणं नाम तत्र सम्बन्धे एव उद्भूतरूपावच्छिन्नत्वं महत्त्वावच्छिन्नत्वं च निवेशितम्, तर्हि अवच्छिन्नत्वं नाम तत्र व्यापकत्वम् अथवा सामानाधिकरण्यं तु न्यूनातिन्यूनम् अपेक्षते, तर्हि यस्मिन् उद्भूतरूपं साक्षात् सम्भवति यस्मिन् च महत्त्वं च सम्भवति तत्र विद्यमानस्यैव पदार्थस्य चक्षुःसंयुक्तसमवायसम्बन्धेन प्रत्यक्षं भवति न त्वन्यथा इति उच्यते, तर्हि इदानीं घटगतं यन्नीलरूपं तत्र महत्त्वमस्ति महत्त्वसम्बन्धः अस्ति, एवमेव उद्भूतरूपसम्बन्धोऽपि वर्तते, तर्हि तद्गतनीलत्वजातेः जातौ विद्यमानस्य चक्षुःसंयुक्तसमवायसम्बन्धस्य महत्त्वावच्छिन्नत्वम् उद्भूतरूपावच्छिन्नत्वम् इति उभयमपि अस्ति इत्यतः उद्भूतरूपावच्छिन्नमहत्त्वावच्छिन्नचक्षुःसंयुक्तसमवायः घटगतनीलगतनीलत्वेन सह एव विद्यते, न तु परमाणुगतनीलगतनीलत्वेन सह, इत्यतः घटगतनीलगतनीलत्वमेव प्रत्यक्षं भवति न तु परमाणुगतनीलगतनीलत्वम् इति उच्यते, तस्मात् उद्भूतरूपावच्छिन्नमहत्त्वावच्छिन्नचक्षुःसंयुक्तसमवायस्य द्रव्यसमवेतचाक्षुषे, एवमेव
तादृश संयुक्त समवेत समवायस्य द्रव्य समवेत समवेत चाक्षुषे कारणत्वं वाच्यम्। तर्हि तत्रापि उद्भूत रूपावच्छिन्न महत्वावच्छिन्न चक्षु संयुक्त समवेत समवायस्यैव कारणत्वं इत्येवं रूपेण वक्तव्यम्। इत्थं च अतः किं भवति, इत्थं च परमाणु नीलादौ नीलत्वादि ग्रह न नीलत्वादि ग्रहः। किमर्थं? परमाणु चक्षुसंयोगस्य महत्वावच्छिन्नत्वाभावात्। ओ क्षम्यताम्। तर्हि पूर्वम् उद्भूतरूपावच्छिन्नत्वम् एवं महत्वावच्छिन्नत्वं समवायस्य इति नाभिप्रेतम् अपि तु संयोगस्य चक्षुस्संयुक्तसमवायः इत्यत्र यः संयोगः सः संयोगः चक्षुस्संयोगः उद्भूतरूपावच्छिन्नः महत्वावच्छिन्नश्च भवेत्। नाम अभिप्रायः कः? येन द्रव्येण सह इन्द्रियसंयोगः भवति तस्मिन् द्रव्ये महत्त्वम् उद्भूतरूपञ्च विद्यते चेदेव तद्गत संयोगः। नाम तत्र द्रव्ये विद्यमानः यः इन्द्रियसंयोगः सः उद्भूतरूपावच्छिन्नः महत्वावच्छिन्नश्च भवति। तादृश संयुक्त नाम संयोग विशिष्ट समवाय सम्बन्धस्य कारणत्वम् इत्येवं रूपेण प्रकृते अभिप्रेतम्। तर्हि किं जातम्? इदानीं परमाणौ यः चक्षुस्संयोगः सः चक्षुस्संयोगः उद्भूतरूपावच्छिन्नः महत्वावच्छिन्नश्च। श्रूयते खलु? आम् तर्हि प्रकृते किमुक्तम् इत्युक्तौ उद्भूतरूपावच्छिन्नः महत्वावच्छिन्नश्च चक्षुस्संयोगः न तु समवायः संयुक्तसमवायः अथवा संयुक्तसंवेदसमवायः इति। तथा च परमाणौ विद्यमानः यः चक्षुस्संयोगः सः उद्भूतरूपावच्छिन्नो वा महत्वावच्छिन्नो वा न भवति। किमर्थम्? परमाणौ महत्वस्य उद्भूत महत्वस्य अभावात्। अतः तत्र महत्त्वावच्छिन्नत्वाभावात् तत्र यद्यपि उद्भूतरूपावच्छिन्नत्वमस्ति तथापि महत्त्वावच्छिन्नत्वं नास्ति इत्यतः परमाणुगतनीलगतनीलत्वं नैव गृह्यते। एवमेव तत्र चक्षुस्संयोगस्य एवं वायुस्थले तावत् वायो विद्यमानः यः चक्षुस्संयोगः सः तावत् चक्षुसंयोगो वा अथवा चक्षुसंयोगः इति चक्षुसंयोगः सः तावत् उद्भूतरूपावच्छिन्नो न वायो रूपाभावात् इत्यतः तद्गतसत्तायाः चाक्षुषप्रत्यक्षापत्तिः इति नास्ति। तत्र चक्षुस्संयोगस्य रूपावच्छिन्नत्वाभावात् एवं यत्र घटस्य एवमेव न अपि तु यदा घटः गृह्यते एकत्र प्रकाशवति प्रदेशे यदा घटस्थाप्यते तदा यदा घटः गृह्यते तत्र किञ्चित् विचारयामश्चेत् तत्र यस् नाम येन भागेन सह चक्षुस्संयोगः तस्यैव प्रत्यक्षं भवति। नाम पुरतः विद्यमानभागस्यैव नाम घटस्य एकस्य एव पार्श्वस्य अस्माकं प्रत्यक्षं भवति, घटस्य पृष्ठभागस्य चक्षुस्संयोगेण ग्रहणं न भवति। किन्तु तत्र घटस्य यः पुरतः विद्यमानः पूर्वभागः तस्यैव तत्र प्रत्यक्षं भवति। तदेव उच्यते एवं यत्र घटस्य पृष्ठावच्छेदेन आलोकसंयोगः चक्षुस्संयोगस्तु अग्रावच्छेदेन तत्र घटप्रत्यक्ष अभावात् आलोकसंयोगावच्छिन्नत्वम् आलोकसंयोगावच्छिन्नत्वं चक्षुस्संयोगे विशेषणं देयं। तर्हि आलोकसंयोगावच्छिन्नः यः चक्षुस्संयोगः तत्र प्रकाशवत् देशे प्रकाशः घटस्य परितः अपि भवति। नाम आलोकसंयोगः सर्वांशे घटे तत्र घटेन सह तत्र भवति यद्यपि तथापि पृष्ठावच्छेदेन चक्षुस्संयोगस्य अभावात् पृष्ठावच्छिन्नघटस्य प्रत्यक्षं न भवति। पृष्ठदेशे यः घटः पृष्ठदेशावच्छिन्नस्य घटस्य प्रत्यक्षं न भवति किन्तु अग्रदेशावच्छिन्नस्यैव घटस्य प्रत्यक्षं कुतः इत्युक्तौ तत्रैव चक्षुस्संयोगः अस्ति। तर्हि चक्षुस्संयोगे आलोकसंयोगावच्छिन्नत्वम् इत्यपि विशेषणं देयम्। इदम् अन्यत्रापि अस्माकम् अत्र अस्य प्रयोजनमस्ति। यथा अन्धकारे घटः अस्ति तर्हि तत्र ते तादृशघटेन सह चक्षुस्संयोगः यद्यप्यस्ति स च चक्षुस्संयोगः महत्वावच्छिन्नः उद्भूतरूपावच्छिन्नश्चेदपि घटस्य कुतो न प्रत्यक्षम् इत्युक्तौ तत्र आलोकसंयोगाभावः। अतः चक्षुस्संयोगे
आलोकसंयोगावच्छिन्नत्वम् अपि तत्र विशेषणं तत्र विशिष्य तत्र कारणं भवति। तर्हि किं जातम्? आलोकसंयोगावच्छिन्न महत्त्वावच्छिन्न उद्भूतरूपावच्छिन्न चक्षुःसंयोगस्य तादृशचक्षुःसंयुक्तसमवायस्य तादृशचक्षुःसंयुक्तसमवेदसमवायस्यैव तत्र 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 प्रत्यक्षे चाक्षुषप्रत्यक्षे कारणम् इति विशिष्य इदानीं चाक्षुषप्रत्यक्षे अन्यान्यपि सहकारिकारणानि किं किम् इति तत्र उक्तानि भवन्ति। एवं यत्र घटस्य पृष्ठावच्छेदेन आलोकसंयोगः चक्षुःसंयोगस्तु अग्रावच्छेदेन तत्र घटप्रत्यक्षाभावात् आलोकसंयोगावच्छिन्नत्वं चक्षुःसंयोगे विशेषणं देयम्। एवम् इति चाक्षुषस्थले उक्तं। स्पार्शनस्थले आलोकसंयोगस्य अपेक्षा नास्ति, तत्र एवम् उद्भूतरूपस्यापि अपेक्षा नास्ति, किन्तु उद्भूतस्पर्शस्य अपेक्षा अस्ति। उद्भूतस्पर्शावच्छिन्नः एवमेव महत्त्वावच्छिन्नः यः त्वक्संयोगः त्वक्संयुक्तसमवेदसमवायः तादृश त्वक्संयुक्तसमवेदसमवायः समवायः एवं रूपेण तत्र तेषां तत्र सन्निकर्षाणां तत्तत् स्पार्शनप्रत्यक्षे कारणम् इति वक्तव्यम्। एवं द्रव्यस्पार्शनप्रत्यक्षे त्वक्संयोगः कारणं, द्रव्यसमवेतस्पार्शनप्रत्यक्षे त्वक्संयुक्तसमवायः, द्रव्यसमवेतसमवेतस्पार्शनप्रत्यक्षे त्वक्संयुक्तसमवेतसमवायः कारणम्। अत्रापि महत्त्वावच्छिन्नत्वम् उद्भूतस्पर्शावच्छिन्नत्वं च पूर्ववदेव बोध्यम्। अत्र पश्यन्तु, उद्भूतस्पर्शावच्छिन्नत्वं महत्त्वावच्छिन्नत्वमेव, आलोकसंयोगावच्छिन्नत्वं नास्ति, उद्भूतरूपावच्छिन्नत्वं नास्ति। तर्हि एवं स्पार्शनप्रत्यक्षस्थले कारणत्वम्। एवं गन्धप्रत्यक्षे इदानीं पश्यन्तु, गन्धप्रत्यक्षे घ्राणसंयुक्तसमवायः, एवमेव गन्धसमवेतघ्राणजप्रत्यक्षे घ्राणजन्यप्रत्यक्षे घ्राणसंयुक्तसमवेतसमवायः कारणम्। एवं रसप्रत्यक्षे रसनासंयुक्तसमवायः, रससमवेत रासनप्रत्यक्षे रसनासंयुक्तसमवेतसमवायः कारणम्। अत्रापि महत्त्वावच्छिन्नत्वादिकं महत्त्वावच्छिन्नत्वं निवेशनीयम्, उद्भूत रसावच्छिन्नत्वम् उद्भूत गन्धावच्छिन्नत्वमपि चिन्तनीयमेव, यतः परमाणुस्थले उपपादनार्थम्। परमाणोः किमर्थं न प्रत्यक्षं, परमाणुगतस्य गन्धस्य कुतो न प्रत्यक्षम् इति उपपादयितुम् इदं सर्वमपि वक्तव्यमेव। शब्दप्रत्यक्षे श्रोत्रावच्छिन्नसमवायः, शब्दसमवेतश्रावणप्रत्यक्षे श्रोत्रावच्छिन्नसमवेतसमवायः कारणम्। अत्र सर्वत्र प्रत्यक्षं लौकिकं बोध्यम्। इदानीम् यद्यत् प्रत्यक्षम् उक्तं तत्सर्वं लौकिकप्रत्यक्षं, यतः अग्रे अलौकिकप्रत्यक्षमपि निरूपयिष्यते। तत्र कदाचित् इन्द्रियसम्बन्धं विनापि अलौकिकं प्रत्यक्षं भवति इति, अतः तत्र पृथक्त एव तत्र कार्यकारणभावः विचारणीयः। वक्षमाणम् अलौकिकं प्रत्यक्षम् इन्द्रियसंयोगादिकं विना अपि भवति इति। एवमेव इदानीं मानसप्रत्यक्षस्थले, बाह्यप्रत्यक्षस्थले एतावता निरूपणं कृतम्। इतः परं मानसप्रत्यक्षस्थले एवम् आत्मनः प्रत्यक्षे मनस्संयोगः आत्मसमवेत, मानसप्रत्यक्षे मनस्संयुक्तसमवायः आत्मसमवेतसमवेत मानसप्रत्यक्षे मनस्संयुक्तसमवेतसमवायः कारणं जातम्। इदानीम् अभावप्रत्यक्षमेकम् अतिरिक्तम्। तर्हि अभावप्रत्यक्षे समवायप्रत्यक्षे च इन्द्रियसम्बद्धविशेषणता हेतुः। इदानीं समवायः प्रत्यक्षमिति नैयायिकानां मतं, वैशेषिकानां मते समवायः न प्रत्यक्षः, तदेव उच्यते। वैशेषिकमते तु समवायः न प्रत्यक्षः। अत्र अवान्तर नाम अत्यन्तम् एवं रीत्या तत्र तत्र वैशेषिकन्यायमतयोः प्राचीननव्यमतयोः तत्र तत्र वैलक्षण्यं भवति। इदं सर्वम् अत्रैव आगच्छति, अत्र एवम् अन्ततो गत्वा दिनकर्यादिषु एव आगच्छति, अन्यत्र कुत्रापि नैव विचार्यते। अतः एते यद्यपि अंशाः अत्यन्तं न्यूनाः भान्ति, तथापि एतेषाम् अत्यन्तं प्रामुख्यम् अस्ति। यतः यथा वायुः वैशेषिकाणां मते न प्रत्यक्षं, नैयायिकानां मते प्रत्यक्षम्, एवं प्राचीनानां मते किञ्चित् न प्रत्यक्षं, नवीनानां मते प्रत्यक्षम्, एवं पीलुपाकवादः पिठरपाकवादः इति अत्यन्तं तत्र स्वल्पभेदाः भवन्ति, मतभेदाः, ते सर्वेपि अस्माभिः तत्र स्मरणीयाः एव भवन्ति। वैशेषिकमते तु समवायः न प्रत्यक्षः। तर्हि समवायप्रत्यक्षे अभावप्रत्यक्षे इन्द्रियसंयुक्तविशेषणता इत्येवं रूपेण तत्र इन्द्रियसंयुक्तविशेषणता तत्र कारणं भवति इति उच्यते वैशेष नैयायिकमते। अत्र यद्यपि विशेषणता नानाविधा, अत्रैव पूर्वमपि तथागतमेव, यथा पञ्चविधसन्निकर्षाः पञ्चविधविशेषणताः सम्भवन्ति। चक्षु इन्द्रियसंयुक्तविशेषणता, इन्द्रियसंयुक्तसमवायविशेषणता, इन्द्रियसंयुक्तसमवेतसमवायविशेषणता, समवायविशेषणता, समवेतसमवायविशेषणता इति पञ्चविधविशेषणता
विशेषणविशेषभावसन्निकर्षः इति वक्तुं शक्यते। तथापि किमर्थम् एकदा एव तस्य ग्रहणं गणना किमर्थम् इति अत्र विचार्यते। अत्र यद्यपि विशेषणता नानाविधा तथा हि विशेषणता कथं नानाविधा, भूतलादौ घटाद्यभावः संयुक्तविशेषणतया गृह्यते संयुक्तविशेषणतया। संख्यादौ रूपाभावः, संख्यायां गुणे गुणानङ्गीकारात् संख्यायां रूपं नास्ति, तर्हि संख्यायां संख्याधर्मिकरूपाभावप्रत्यक्षे इन्द्रियसंयुक्तसमवायविशेषणता रूपाद्यभावः समवेतविशेषणतया। संख्यात्तवादौ रूपाद्यभावः, संख्यात्वे रूपं नास्ति, तर्हि संख्यात्वे रूपं नास्ति इति प्रत्यक्षं प्रति संयुक्तसमवेतविशेषणता संयुक्तसमवेतसमवेतविशेषणतया तस्य ग्रहणम्। शब्दाभावः केवलश्रोत्रावच्छिन्नविशेषणतया। कादौ खत्वाभावः, नाम ककारे खत्वं नास्ति, ककारे कत्वमेव अस्ति न तु खत्वं। तर्हि ककारे नाम ककारे कवर्णे यः खत्वस्य अभावः तत् श्रोत्रावच्छिन्नसमवेतविशेषणतया। एवं कत्वावच्छिन्नाभावे गत्वाभावः श्रोत्रावच्छिन्नविशेषणविशेषणतया इत्येवं रूपेण घटाभावादौ पटाभावः चक्षुःसंयुक्तविशेषणविशेषणतया इति बहुविधम् उच्यते, पञ्चविधमेव न, इतोप्यधिकमत्र उच्यते। अभावधर्मिक अभावप्रत्यक्षम् इत्यादिकमपि अत्र उच्यते। चक्षुःसंयुक्तविशेषणविशेषणता चक्षुःसंयुक्तविशेषणतया घटाभावस्य भूतले घटाभावस्य प्रत्यक्षं, घटाभावे यः पटाभावः तस्य प्रत्यक्षे चक्षुःसंयुक्तविशेषणविशेषणता इति इतोपि तत्र नानाविधाः तत्र सन्निकर्षाः तत्र उच्यन्ते। एवम् अन्यत् व्यूह्यं तथापि, तर्हि एतेषां बहुविधविशेषणविशेषभावसन्निकर्षः अस्ति खलु इति चेत् तथापि विशेषणतात्वरूपेण एकैव सा गण्यते। विशेषणतात्वेन रूपेण तत्र एका एव एकत्वेनैव तस्य ग्रहणम्। अत एव तत्र षड्विधाः एव सन्निकर्षाः। किमर्थम् एवं वक्तव्यं, यावन्ति सम्भवन्ति ते तावतां सर्वेषां गणना सम्भवति खलु इति चेत् षोडशसन्निकर्षः इति तत्र सिद्धान्तः, नैयायिकसिद्धान्तः, तदनुरोधेन प्रकृते षड्विधाः एव सन्निकर्षाः इति अस्माभिर्ज्ञातव्यम्। अन्यथा षोडशसन्निकर्षः इति प्राचां प्रपादो व्याहन्येतेति। अतः षड्विधसन्निकर्षाः अपि तत्र इति उपपादयितुमेव तत्र विशेषणतात्वेन रूपेण अनुगतेन रूपेण तस्य ग्रहणं कृतम् इति। अग्रे अभावप्रत्यक्षे अन्यदपि सहकारिकारणं, यथा वा चाक्षुषप्रत्यक्षे, यथा वा भावप्रत्यक्षे रूपा उद्भूतरूपादिकं यथा वा तत्र सहकारिकारणतया अपेक्षते, अभावप्रत्यक्षे योग्यानुपलब्धिः इति किञ्चित् तत्र सहकारिकारणतया अपेक्षते। तत् अग्रिमपाठे तत् पठामः, अत्र एतावदेव।